भगवते वासुदेवाय। स्वागत है आप सभी का हमारे YouTube चैनल भक्ति रसामृत पीयूष में। आप सभी को आज सफला एकादशी की हार्दिक शुभकामनाएं। भगवान नारायण आप सभी का जीवन मंगल करें। आइए आज सफला एकादशी के पावन शुभ पर्व पर आप और हम सभी लोग मिलकर श्री गोपाल अक्षय कवच का पाठ करें। ओम श्री नारायणाय नमः। श्री नारदोवाच इंद्राद्यमरवर्गेषु ब्रह्मन् यत् परमाद्भुतम् अक्षयं कवचं नाम कथयस्व मम प्रभो। यद्भक्त्वा कर्ण्यवीरस्तु त्रैलोक्यविजयो भवेत्। ब्रह्मोवाच शृणु मुनिश्रेष्ठ कवचं परमाद्भुतम् इन्द्रादिदेववृन्दैस्स नारायणमुखाच्छ्रितम्। त्रैलोक्यविजयस्यास्य कवचस्य प्रजापतिः ऋषिस्छन्दो देवता च सदा नारायणः प्रभु। ॐ अस्य श्रीत्रैलोक्यविजयाक्षयकवचस्य प्रजापतिऋषिः श्रीनारायणः परमात्मा देवताः धर्मार्थकाममोक्षार्थे पाठे विनियोगः। पादौ रक्षतु गोविन्दो जङ्घे पातु जगत्प्रभु। उरुद्वौ केशवः पातु कटी दामोदरस्ततः। वदनं श्रीहरिः पातु नाडीदेशं च मेच्युतः। वामपार्श्व तथा विष्णुर्दक्षिणं च सुदर्शनः। बाहुमूले वासुदेवा हृदयं च जनार्दनः। कण्ठं पातु वराहस्य कृष्णस्य मुखमण्डलम्। कर्णो मे माधवः पातु ऋषिकेशस्य नासिके। नेत्रे नारायणः पातु ललाटं गरुडध्वजः। कपोलं केशवः पातु चक्रपाणिः शिरस्तथा। प्रभाते माधवः पातु मध्याह्ने मधुसूदनः। दिनान्ते दैत्यनाशस्य रात्रौ रक्षतु चन्द्रमा। पूर्वस्यां पुण्डरीकाक्षो वायव्यां च जनार्दनः। इति ते कथितं वत्स सर्वमन्त्रोघविग्रहम्। तव स्नेहान्मयाख्यातं न वक्तव्यं तु कस्यचित्। कवचं धारयेद्यस्तु साधको दक्षिणे भुजे। देवा मनुष्या गन्धर्वा यज्ञास्तस्य न संशयः। योषि द्वामभुजे चैव पुरुषो दक्षिणे भुजे। निभृयात् कवचं पुण्यं सर्वसिद्धियुतो भवेत्। कण्ठे यो धारयेते तद् कवचं मृत्स्वरूपिणम्। युद्धे जयमवाप्नोति द्यूते वादे च साधकः। सर्वथा जयमाप्नोति निश्चितं जन्म जन्मनि। अपुत्रो लभते पुत्रं रोगनाशस्तथा भवेत्। सर्वतापप्रमुक्तस्य विष्णुलोकं स गच्छति। श्रीनारदोवाच इन्द्राद्यमरवर्गेषु ब्रह्मन् यत् परमाद्भुतम् अक्षयं कवचं नाम कथयस्व मम प्रभो। यद्भक्त्वा कर्ण्यवीरस्तु त्रैलोक्यविजयो भवेत्। ब्रह्मोवाच शृणु पुत्रमुनिश्रेष्ठ कवचं परमाद्भुतम्
इन्द्रादिदेववृन्दैः नारायणमुखाच्छ्रितम् त्रैलोक्यविजयस्यास्य कवचस्य प्रजापतिः ऋषिः छन्दो देवता च सदा नारायणः प्रभुः। ॐ अस्य श्रीत्रैलोक्यविजयाक्षयकवचस्य प्रजापतिऋषिः श्रीनारायणः परमात्मा देवता धर्मार्थकाममोक्षार्थे पाठे विनियोगः। पादौ रक्षतु गोविन्दो जङ्घे पातु जगत्प्रभुः उरुद्वौ केशवः पातु कटी दामोदरस्ततः वदनं श्रीहरिः पातु नाडीदेशं च मेच्युतः वामपार्श्व तथा विष्णुर्दक्षिणं च सुदर्शनः बाहुमूले वासुदेवा हृदयं च जनार्दनः कण्ठं पातु वराहस्य कृष्णस्य मुखमण्डलम् कर्णो मे माधवः पातु ऋषिकेशस्य नासिके नेत्रे नारायणः पातु ललाटं गरुडध्वजः कपोलं केशवः पातु चक्रपाणिः शिरस्तथा प्रभाते माधवः पातु मध्याह्ने मधुसूदनः दिनान्ते दैत्यनाशस्य रात्रौ रक्षतु चन्द्रमा पूर्वस्यां पुण्डरीकाक्षो वायव्यां च जनार्दनः इति ते कथितं वत्स सर्वमन्त्रोघविग्रहम् तव स्नेहान्मयाख्यातं न वक्तव्यं तु कस्यचित् कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा यज्ञास्तस्य न संशयः योषि द्वामभुजे चैव पुरुषो दक्षिणे भुजे निभृयात् कवचं पुण्यं सर्वसिद्धियुतो भवेत् कण्ठे यो धारयेते तद् कवचं मृत्स्वरूपिणम् युद्धे जयमवाप्नोति द्यूते वादे च साधकः सर्वथा जयमाप्नोति निश्चितं जन्म जन्मनि अपुत्रो लभते पुत्रं रोगनाशस्तथा भवेत् सर्वतापप्रमुक्तस्य विष्णुलोकं स गच्छति। श्रीनारदोवाच इन्द्राद्यमरवर्गेषु ब्रह्मन् यत् परमाद्भुतम् अक्षयं कवचं नाम कथयस्व मम प्रभो यद्भक्त्वा कर्ण्यवीरस्तु त्रैलोक्यविजयो भवेत्। ब्रह्मोवाच शृणु पुत्रमुनिश्रेष्ठ कवचं परमाद्भुतम् इन्द्रादिदेववृन्दैः नारायणमुखाच्छ्रितम् त्रैलोक्यविजयस्यास्य कवचस्य प्रजापतिः ऋषिः छन्दो देवता च सदा नारायणः प्रभुः। ॐ अस्य श्रीत्रैलोक्यविजयाक्षयकवचस्य प्रजापतिऋषिः श्रीनारायणः परमात्मा देवता धर्मार्थकाममोक्षार्थे पाठे विनियोगः। पादौ रक्षतु गोविन्दो जङ्घे पातु जगत्प्रभुः उरुद्वौ केशवः पातु कटी दामोदरस्ततः वदनं श्रीहरिः पातु नाडीदेशं च मेच्युतः वामपार्श्व तथा विष्णुर्दक्षिणं च सुदर्शनः
बाहुमूले वासुदेवाहृदयं च जनार्दनः कण्ठं पातु वराहस्य कृष्णस्य मुखमण्डलम् कर्णो मे माधवः पातु ऋषिकेशस्य नासिके नेत्रे नारायणः पातु ललाटं गरुडध्वजः कपोलं केशवः पातु चक्रपाणिः शिरस्तथा प्रभाते माधवः पातु मध्याह्ने मधुसूदनः दिनान्ते दैत्यनाशस्य रात्रौ रक्षतु चन्द्रमा पूर्वस्यां पुण्डरीकाक्षो वायव्यां च जनार्दनः इति ते कथितं वत्स सर्वमन्त्रोघविग्रहम् तव स्नेहान्मयाख्यातं न वक्तव्यं तु कस्यचित् कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा यज्ञास्तस्य न संशयः योषि द्वामभुजे चैव पुरुषो दक्षिणे भुजे निभृयात् कवचं पुण्यं सर्वसिद्धियुतो भवेत् कण्ठे यो धारयेते तद् कवचं मृत्स्वरूपिणम् युद्धे जयमवाप्नोति द्यूते वादे च साधकः सर्वथा जयमाप्नोति निश्चितं जन्म जन्मनि अपुत्रो लभते पुत्रं रोगनाशस्तथा भवेत् सर्वतापप्रमुक्तस्य विष्णुलोकं स गच्छति। श्रीनारद उवाच इन्द्राद्यमरवर्गेषु ब्रह्मन् यत् परमाद्भुतम् अक्षयं कवचं नाम कथयस्व मम प्रभो यद्भक्त्वा कर्ण्यवीरस्तु त्रैलोक्यविजयो भवेत्। ब्रह्मोवाच शृणु पुत्रमुनिश्रेष्ठ कवचं परमाद्भुतम् इन्द्रादिदेववृन्दैः नारायणमुखाच्छ्रितम् त्रैलोक्यविजयस्यास्य कवचस्य प्रजापतिः ऋषिः छन्दो देवता च सदा नारायणः प्रभु। ॐ अस्य श्रीत्रैलोक्यविजयाक्षयकवचस्य प्रजापतिऋषिः श्रीनारायणः परमात्मा देवताः धर्मार्थकाममोक्षार्थे पाठे विनियोगः। पादौ रक्षतु गोविन्दो जङ्घे पातु जगत्प्रभु उरुद्वौ केशवः पातु कटी दामोदरस्ततः वदनं श्रीहरिः पातु नाडीदेशं च मेच्युतः वामपार्श्व तथा विष्णुर्दक्षिणं च सुदर्शनः बाहुमूले वासुदेवाहृदयं च जनार्दनः कण्ठं पातु वराहस्य कृष्णस्य मुखमण्डलम् कर्णो मे माधवः पातु ऋषिकेशस्य नासिके नेत्रे नारायणः पातु ललाटं गरुडध्वजः कपोलं केशवः पातु चक्रपाणिः शिरस्तथा प्रभाते माधवः पातु मध्याह्ने मधुसूदनः दिनान्ते दैत्यनाशस्य रात्रौ रक्षतु चन्द्रमा पूर्वस्यां पुण्डरीकाक्षो वायव्यां च जनार्दनः। इति ते कथितं वत्स सर्वमन्त्रोघविग्रहम्
तव स्नेहान्मयाख्यातं न वक्तव्यं तु कस्यचित् कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा यज्ञास्तस्य न संशयः योषिद्वामभुजे चैव पुरुषो दक्षिणे भुजे निभृयात् कवचं पुण्यं सर्वसिद्धियुतो भवेत् कण्ठे यो धारयेते तद् कवचं मृत्स्वरूपिणम् युद्धे जयमवाप्नोति द्यूते वादे च साधकः सर्वथा जयमाप्नोति निश्चितं जन्म जन्मनि अपुत्रो लभते पुत्रं रोगनाशस्तथा भवेत् सर्वतापप्रमुक्तस्य विष्णुलोकं स गच्छति।